श्री वेंकटेश्वर वज्रकवच स्तोत्रम्। ओं मार्कण्डेय उवाच नारायणं परं ब्रह्म सर्वकारणकारणं प्रपद्ये वेंकटेशाख्यं तदेव कवचं मम। सहस्रशीरुषा पुरुषो वेंकटेशः शिरोवत् प्राणेशः प्राणनिलयः प्राणान् रक्षतु मे हरिः। आकाशरात्सुतानाथ आत्मानं मे सदावत् देवदेवोत्तमोपायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन् नित्यं मृत्युन्तरति निर्भयः। इति मार्कण्डेयकृत श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रम्। एतत्फलं श्रीवेङ्कटेश्वरचरणारविन्दार्पणमस्तु।